ॐ श्रीमन्महागणाधिपतये नमः। नमः श्रीगुरुभ्यो नमः। हरिः ॐ। ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसादनं श्रीगुरुभ्यो नमः। हरिः हरिः ॐ। ॐ। हस्तं प्रक्षाल्य अपवित्र पवित्रो वा सर्वावस्थाङ्गतो विवास्परे पुण्डरीकाक्षस्वाभ्यान्तरशुचिः। पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः। आचम्या केशवाय स्वाहा, ॐ नारायणाय स्वाहा, ॐ माधवाय स्वाहा, ॐ गोविन्दाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, सङ्कर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, दोक्षिराय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरगे नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमो नमः। उत्तिष्ठन्तु भूतपिशाचाः, एते भूमिभारकाः, एतेषामविरोधेन ब्रह्मकर्म समारभे। ॐ भूः। ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम्। तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापोऽधिगोत्रितमृतं ब्रह्म भूर्भुवः सुवरोम्। शुभाभ्यां शुभे शोभने मुहूर्ते श्रीमहाविष्णुराज्ञया प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भारतवर्षे भरतखण्डे मेरोर्दक्षिणभागे श्रीशैलस्य वायव्यप्रदेशे कृष्णा गोदावर्योर्मध्यदेशे भगवदालय भगवत्सन्निधौ समस्तदेवता ब्राह्मण हरिहर गुरुजन्मसन्निधौ अस्मिन् वर्तमानव्यावहारिकचान्द्रमानेन श्री शुभकृत्नाम संवत्सरे उत्तरायणे वसन्त ऋतु वैशाखमासे शुक्लपक्षे दशम्यां ऋतु वासरः वासरस्तु शुभवासरेषु शुभयोगे शुभकरण। वासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुण विशेषण विशिष्टायां शुभतिथौ श्री परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीत्यर्थं श्रीमान् श्रीमतः गोत्रः नामधेयः। श्रीमान् श्रीमतः गोत्रः भरद्वाजगोत्रोद्भवस्य। गोत्रोद्भवस्य। भरद्वाजगोत्रोद्भवस्य आदित्यकिशोरनामधेयस्य विष्णुगोत्रोद्भवस्य सौम्य वेङ्कटेशय्यनामधेयस्य विष्णुगोत्रोद्भवस्य प्रेम कुमारनामधेयस्य विष्णुगोत्रोद्भवस्य भाग्यलक्ष्मीनामधेयस्य विष्णुगोत्रोद्भवस्य हरीशनामधेयस्य परमेश्वरगोत्रोद्भवस्य ईश्वरशङ्करनामधेयस्य परमेश्वरगोत्रोद्भवस्य गौरी ओमनाकुट्टन्नामधेयस्य दिग्विजयनायुडुनामधेयस्याः परमेश्वरगोत्रोद्भवस्य राजानामधेयस्य लक्ष्मीनारायण परमेश्वरगोत्रोद्भवस्य लक्ष्मीनारायणनामधेयस्य परमेश्वरगोत्रोद्भवस्य प्रख्यातसूडानामधेयस्य परमेश्वरगोत्रोद्भवस्य कार्लेस् स्लेट् खान् नामधेयस्य परमेश्वरगोत्रोद्भवस्याः ब्रियान् पोल्सन् नामधेयस्य विष्णुगोत्रोद्भवस्य वेङ्कटेशयनामधेयस्य विष्णुगोत्रोद्भवस्य चिदानन्द सुदर्शन नामधेयस्य विष्णुगोत्रोद्भवस्य शशाङ्कराव नामधेयस्य परमेश्वरगोत्रोद्भवस्य पृथ्वीशिवानामधेयस्य विष्णुगोत्रोद्भवस्य वनितानामधेयस्य परमेश्वरगोत्रोद्भवस्य सुचेतन खान नामधेयस्य परमेश्वरगोत्रोद्भवस्य शर्मिष्ठा सुरेश नामधेयस्याः परमेश्वरगोत्रोद्भवस्य रक्षा सुरेश नामधेयस्य विष्णुगोत्रोद्भवस्य नयना नामधेयस्य परमेश्वरगोत्रोद्भवस्य गीता नामधेयस्य ज्योत्स्ना नामधेयस्य कुशल नामधेयस्य शरण नामधेयस्य परमेश्वरगोत्रोद्भवस्य प्रणव नामधेयस्य शालिनी परमेश्वरगोत्रोद्भवस्य शालिनी नामधेयस्य मिथिल कटोत्कर नामधेयस्य परमेश्वरगोत्रोद्भवस्य कृष्णकुमार नामधेयस्य परमेश्वरगोत्रोद्भवस्य रेखा किशन नामधेयस्य परमेश्वरगोत्रोद्भवस्य रंजित कटारा नामधेयस्य परमेश्वरगोत्रोद्भवस्य रिचार्ड रोजारियो नामधेयस्य परमेश्वरगोत्रोद्भवस्य सनाह नामधेयस्य विष्णुगोत्रोद्भवस्य सविता नामधेयस्य परमेश्वरगोत्रोद्भवस्य नारायणमूर्ति नामधेयस्य परमेश्वरगोत्रोद्भवस्य पूर्णिमामूर्ति नामधेयस्य परमेश्वरगोत्रोद्भवस्य वैलेटो रोजोरिया नामधेयस्य परमेश्वरगोत्रोद्भवस्य भारती नामधेयस्य परमेश्वरगोत्रोद्भवस्य रोहितमूर्ति नामधेयस्य परमेश्वरगोत्रोद्भवस्य पद्मजा नामधेयस्य वासुदेव नामधेयस्य कार्ती नामधेयस्य मानसा नामधेयस्य परमेश्वरगोत्रोद्भवस्य सरस्वती नामधेयस्य हेमवती नामधेयस्य प्रकाश नामधेयस्य शोभा नामधेयस्य परमेश्वरगोत्रोद्भवस्य आनंद विजयसिंहा नामधेयस्य परमेश्वरगोत्रोद्भवस्य अंजना नामधेयस्य अभिनामधेयस्य उदय नामधेयस्य परमेश्वरगोत्रोद्भवस्य डॉन जॉन फिलिप नामधेयस्य परमेश्वरगोत्रोद्भवस्य हरिकृष्ण नामधेयस्य परमेश्वरगोत्रोद्भवस्य हर्षा नामधेयस्य परमेश्वरगोत्रोद्भवस्य हानि राज नामधेयस्य परमेश्वरगोत्रोद्भवस्याः। मेरी रोजारियो नामधेयस्य ग्रेस रोजारियो नामधेयस्य कैरन् नामधेयस्य परमेश्वरगोत्रोद्भवस्य जैडन् नामधेयस्य परमेश्वरगोत्रोद्भवस्य उपेन्द्र नामधेयस्य विनय नामधेयस्य सकुटुम्बानामायुष्याभिवृद्ध्यर्थम् इष्टकाम्यार्थफलसिद्ध्यर्थं धर्मार्थ काम्यमोक्षचतुर्विधफलपुरुषार्थसिद्ध्यर्थम् यजमानस्य शनैश्चर यजमानस्य सङ्कल्पितानुसारेण शनैश्चरग्रह योदोषखण्डपीडापरिहारार्थं यजमानस्य शनैश्चरग्रह शुभ एकादश स्थानफलार्थं जातकरीत्या गोचररीत्या अर्धाष्टम अष्टम 7.5 शनि दोषपरिहारार्थं शनैश्चरग्रह शुभ एकादश स्थानफलाप्तिद्वारा राजद्वारे राजमुखे सकलकार्येषु दिग्विजेता फलसिद्ध्यर्थं शनैश्चरग्रह देवता प्रीतये शनिग्रह मूलमन्त्र हवनाख्यं करिष्येत्। अनेन अग्निं प्रतिष्ठापनं करिष्येत्। अग्निं प्रतिष्ठाप्य भूर्भुवस्वरमिति अग्निं प्रतिष्ठाप्य ब्रह्म भूर्भुवस्सुवरो। ब्रह्म भूर्भुवस्सुवरो। ब्रह्म भूर्भुवस्सुवरों चत्वारि शृङ्गा त्रयो अस्य पादा द्वे शीर्षे सप्तहस्तासो अस्या त्रिधा बुद्धो वृषभोरोरपीतिमहो देवो मर्त्यागुम् आविवेश यज्ञेश्वरं ध्यायामि। एष हि देवः प्रतिशो न सर्वाः पूर्वो हि जातसौ गर्भे अन्तः सभिजायमानस्तिष्ठति विश्वमहाग्ने अभिमुखो भव सुमुखो भव सुप्रसन्नो भव वरदो भव युतस्तुष्टमया हविर्गृहाणां भूर्भुवस्सुवः दत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि यो न प्रचोदयात्। सोदकेन बाणेन प्रदक्षिणमग्निं पुरसमोह्य अग्निमलङ्कृत्य अग्नये नमः उतमः नमः उताशने नमः विष्णुवर्धने नमः देवमुखाय नमः सुखाय नमः वैश्वानराय नमः जातवेदसे नमो नमः। अदितेन मन्यस्व मन्यस्व सर्वतेन मन्यस्व देवसवितः प्रसुवा देवसवितः प्रसुवा। एकं द्वे त्रीणि चत्वारि एकं द्वे त्रीणि चत्वारि चिरमध्याभिकार्य पुनरपि प्रत्यभिकारयति त्रीणि चत्वारि मध्याग्ने ज्योति स्वाहा अग्नये वैश्वानराय जातवेदस इतन्नममा सत्त्वस्तीर्या चिरुमध्याद्विरवदायाभिकार्याः विप्रत्यभिकारयति। ओम गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनः सादरज्ञ स्वाहा। महागणाधिपते नमः। श्रुत्वस्तीर्या चिरुमध्याद्विरवदायाभिकार्याः विप्रत्यभिकारयति। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये स्वाहा। लक्ष्मी गणपतग इदं नमः वरसृच्छुपस्तीर्या चरुमध्याद्विरपदायाभिकार्याः विप्रत्यभिकारगति। आदित्यागत सोमाय मङ्गलाय बुधाय स्वाहा। अत्यादि नवग्रह देवताभ्य इदं नमः पुनःसृच्छुपस्तीर्या चरुमध्याद्विरपदाय अभिकार्याः विप्रत्यभिकारगति। ओम शमाग्निरग्निभ्यस्करच्छन्नस्तवसूर्यः स्वाहा। शनैश्चरग्रहाय इदं नमः पुनःसृच्छुपस्तीर्या चरुमध्याद्विरपदाय अभिकार्याः विप्रत्यभिकारगति। ओम स्वाहा। अमृतमः मृत्युञ्जयाय इदं नमः। शिवमुत्तरतो निधाय प्रधानाहुतिं कोशामः। ओम गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां महागणाधिपतये नमः। ओम गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनः सादरज्ञ स्वाहा। महागणाधिपतये नमः। गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनः सादरज्ञ स्वाहा। महागणाधिपतये नमः। ओम तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा। महागणाधिपतये नमः। तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा। महागणाधिपतये नमः। तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा। महागणाधिपतये नमः। ओम नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तलम्बोदराय एकदन्ताय विघ्नविनाशने शुभसदाय श्रीवर्धमूर्तये नमो नमः स्वाहा। वल्लभगणपतये नमः। प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तलम्बोदराय एकदन्ताय विघ्नविनाशने शुभसदाय श्रीवर्धमूर्तये नमो नमः स्वाहा। वल्लभगणपतये नमः। प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तलम्बोदराय एकदन्ताय विघ्नविनाशने शुभसदाय श्रीवर्धमूर्तये नमो नमः स्वाहा। वल्लभगणपतये नमः। इदं नमः। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरप्रद सर्वजनं मे वशमानक स्वाहा स्वाहा। लक्ष्मी गणपतये नमः। ह्रीं क्लीं क्लौं गणपतये वरवर्त सर्वजनं मे वशमानक स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं क्लौं गणपतये वरवर्त सर्वजनं मे वशमानक स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं क्लौं गणपतये वरवर्त सर्वजनं मे वशमानक स्वाहा स्वाहा। వల్లభ గణపతే నమః। ఓం శ్రీం హ్రీం క్లీం క్లౌం కం గణపతయే వరవరద సర్వజనం మే వశమానగ స్వాహ స్వాహ। వల్లభ గణపతే నమః। తన్నమమ తన్నమమ లక్ష్మీ గణపతి దేవత మహాగణాధిపతి దేవతానుగ్రహ కటాక్ష సిద్ధిరస్తు। సర్వ కార్య ప్రాప్తిరస్తు। ఆదిత్యాది నవగ్రహ దేవత హవనాఖ్యం కరిష్యే। కర్మ కరిష్యే ఓం సూర్యారిష్టే సంప్రాప్తే సూర్యహవనం చకారయేత్ సూర్యహవనం ప్రవక్ష్యామి యజమానస్య ఆత్మపీడోపశాంతయే స్వాహ। సూర్యగ్రహాయ నమః। వర్తమానో నివేశకన్నమృతమత్కంచాహిరణ్యకేన దపితార్థేన దేవో యాతి భువనాని పశ్కన్ స్వాహ। సూర్యగ్రహాయ నమః। కృష్ణేన రజసా వర్తమానో నివేశకన్నమృతమత్కంచాహిరణ్యకేన సవితార్థేన దేవో యాతి భువనాని పశ్కన్ స్వాహ। సూర్యగ్రహాయ నమః। కృష్ణేన రజసా వర్తమానో నివేశకన్నమృతమత్కంచాహిరణ్యకేన సవితార్థేన దేవో యాతి భువనాని పశ్కన్ స్వాహ। సూర్యగ్రహాయ నమః। అగ్నిదూతం వృణీమహే హోతారం విశ్వవేదసం అస్య అగ్నిసుకృతగ్న స్వాహ। అగ్నేయ నమః। కద్రుద్రాగ ప్రజతసేమేషుతమాగతుకసే పూరే మరంతమగుం హృదయ స్వాహ। సూర్యాయ నమః। రమానస్యాదిదేవతా ప్రత్యధిదేవతా సహిత సూర్యగ్రహ ప్రసాద ద్వారా రమానస్య ఆత్మపీడోపశాంతిరస్తు। తథాస్తు। తథాస్తు. ఓం చంద్రారిష్టే సంప్రాప్తే చంద్రహవనం చకారకే చంద్రహవనం ప్రవక్ష్యామి యజమానస్య మనఃపీడోపశాంతయే స్వాహ। ఓమాప్యాయస్వసమేతు విశ్వదస్వమవృష్ణయం భవ భారస్కదంగతే స్వాహ। సూర్యగ్రహాయ నమః। ఓమాప్యాయస్వసమేతు విశ్వదస్వమవృష్ణయం భవ భారస్కదంగతే స్వాహ। చంద్రగ్రహాయ నమః। ఓమాప్యాయస్వసమేతు విశ్వదస్వమవృష్ణయం భవ భారస్కదంగతే స్వాహ। చంద్రగ్రహాయ నమః। అప్సు మే సోమో అబ్రవేదంతర్విశ్వాని భేషజ అగ్నిం చ విశ్వజం భవమాపశ్చ విశ్వభేషజీ స్వాహ। సోమాయ నమః। గౌరీమిమాగసలిలాని తక్షత్యేకపతి సారచష్పది అష్టాపది నవపది భూషి సహస్రా అక్షరా పరమే వ్యోమన్ స్వాహ। గౌర్యాయ నమః। గణమానస్య అధిదేవతా ప్రత్యగతిదేవతా సహిత చంద్రగ్రహ ప్రసాద్ ద్వారా గణమానస్య మనఃపీడోపశాంతిరస్తు। తథాస్తు. కుజారిష్టే సంప్రాప్తే కుజహవనం చకారయేత్ కుజహవనం ప్రవక్ష్యామి రోగ రుణ పీడోపశాంతకే స్వాహ। సూర్యగ్రహాయ నమః। అగ్నిర్మూర్ధాదివః కకుత్పతిః పృథివ్యా అయమపాకం రేతాకం సుజన్మతి స్వాహ। సూర్యగ్రహాయ నమః। అగ్నిర్మూర్ధాదివః కకుత్పతిః పృథివ్యా అయమపాకం రేతాకం సుజన్మతి స్వాహ। సూర్యగ్రహాయ నమః। అగ్నిర్మూర్ధాదివః కకుత్పతిః పృథివ్యా అయమపాకం రేతాకం సుజన్మతి స్వాహ। సూర్యగ్రహాయ నమః। భవానక్షరాని వేచనీ యచ్ఛాన శర్మసప్రథా స్వాహ। సూర్యగ్రహాయ నమః। క్షేత్రస్కపతనామయకం హృదయనే వరిగామసేకామశ్వం పురేత్మాసనాం రాతిదృశే స్వాహ। క్షతవాగాయ నమః। దేవతా ప్రత్యత దేవతా సహిత అంగారగ్రహ దేవతా ప్రసాద సిద్ధి ద్వారా గణమానస్య రోగరుణ పీడోపశాంతిరస్తు। తథాస్తు. ఓం బుధారిష్టే సంప్రాప్తే బుధహవనం చకారకే బుధహవనం ప్రవక్ష్యామి యజమానస్య బుద్ధిపీడోపశాంతకే స్వాహ। సూర్యగ్రహాయ నమః। ఓం ఉద్బుద్ధిస్వాగ్నే ప్రతిడాకృత్యేన మిష్టాపూర్తే సకం త్రిజధామకంచాపనః కర్మగస్తావతరంగిమానమన్వాదాకం హేత్మగితంతమేతక్ స్వాహ। సూర్యగ్రహాయ నమః। ఓం ఉద్బుద్ధిస్వాగ్నే ప్రతిడాకృత్యేన మిష్టాపూర్తే సకం త్రిజధామకంచాపనః కర్మగస్తావతరంగిమానమన్వాదాకం హేత్మగితంతమేతక్ స్వాహ। సూర్యగ్రహాయ నమః। ఉద్బుద్ధిస్వాగ్నే ప్రతిడాకృత్యేన మిష్టాపూర్తే సకం త్రిజధామకంచాపనః కర్మగస్తావతరంగిమానమన్వాదాకం హేత్మగితంతమేతక్ స్వాహ। సూర్యగ్రహాయ నమః। ఇదం విష్ణుర్విచక్రమే త్రిధాన్యతదేవతం సమూఢమస్య భాగం త్రయ స్వాహ। మహావిష్ణవే నమః। సహస్రశీర్షా పురుష సహస్రాక్ష సహస్రపాత్స భౌమిం విష్ణుదో కృత్వా అత్యధిశుద్రాంగలగ్న స్వాహ। సూర్యాయ నమః। రమానస్యాధిదేవతా ప్రత్యగతదేవతా సహిత బుధగ్రహ ప్రసాద్ ద్వారా గణమానస్య బుద్ధిపీడోపశాంతిరస్తు। తథాస్తు। తథాస్తు. ఓం గురువారిష్టే సంప్రాప్తే గురుహవనం చకారయేత్ గురుహవనం ప్రవక్ష్యామి యజమానస్య పీడోపశాంతకే స్వాహ। గురుగ్రహాయ నమః। ప్రజాతస్మాద్రవణందేహ స్వాహ। సూర్యగ్రహాయ నమః। బృహస్పతి అతిగదర్యోరః ఆద్యమద్విభాదికృతమజ్జనేషు యద్యేతగచ్చపసర్త ప్రజాతదస్మాద్రవణందేహ స్వాహ। బృహస్పతిగ్రహాయ నమః। బృహస్పతి అతిగదర్యోరః ఆద్యమద్విభాదికృతమజ్జనేషు యద్యేతగచ్చపసర్త ప్రజాతదస్మాద్రవణందేహ స్వాహ। బృహస్పతిగ్రహాయ నమః। బ్రహ్మజ్ఞానం ప్రథమం పరస్తాదృశీమదస్రుతో వేన అవహ స బుధనయా మమ అస్య విస్తాసతశ్చయో నిమసదశ్చ స్వాహ। బ్రహ్మమూర్తాయ నమః। ఇంద్రం భవ విశ్వదస్పరి హవామహే జనేభ్యः అస్మాకమస్తు కేవల స్వాహ। ఇంద్రాయ నమః। యజమానస్య అధిదేవతా ప్రత్యధిదేవతా సహిత బృహస్పతి గ్రహ దేవతా ప్రసాద్ ద్వారా గణమానస్య పుత్ర పీడోపశాంతిరస్తు। తథాస్తు. ఓం శుక్రాష్టే సంప్రాప్తే శుక్రహవనం చకారయేత్ శుక్రహవనం ప్రవక్ష్యామి రమానస్య కలత్రపీడోపశాంతకే స్వాహ। శుక్రగ్రహాయ నమః। నిగతిగతంతే అన్యదశరూపే అహని ద్యోరిపాసి విశ్వాహి మాయావసస్పధవో భద్రాతే వశన్హరాజనస్తు స్వాహ। శుక్రగ్రహాయ నమః। ఓం శుక్రంతే అన్యగతిగతంతే అన్యదశరూపే అహని ద్యోరిపాసి విశ్వాహి మాయా अपसस्पधाप भद्राते भूषण्यहरात्रस्तु स्वाहा। శుక్రగ్రహాయ నమః। ఓం శుక్రంతే అనిగతికృతంతే అన్యద్విషరూపే అహని ద్యోరివాసి విశ్వాహి మాయావసస్పధాప భద్రాతే భూషణ్యహరాత్రస్తు స్వాహా। శుక్రగ్రహాయ నమః। ఇంద్రాణి మాసనారి సుపత్ని మహమశ్రమం నఃకస్యాపరం ఛందసదామృతే స్వాహా। ఇంద్రముహూర్తాయ నమః। స్వాహా। ఇంద్రముహూర్తాయ నమః। ప్రత్యగత దేవతా సహిత శుక్రగ్రహ దేవతా। प्रसाद्वारा गणमानस्य कलत्रपीडोपशान्तिरस्तु। तथास्तु। गणमानस्य तङ्गा शनैश्चरग्रहदेवतानुकूल्यता प्रसिद्ध्यर्थं शनैश्चरग्रहदेवता हवनाख्यं कर्म करिष्ये। ये नवग्रह में शुक्र ग्रह तक हवन हो गया। अभी शनिचर भगवान का प्रधान होम प्रारंभ हो जाते तुम्हारा नाम से, तो तुम अवेलेबल है तो शनिश्चराय इदं नमः, शनिश्चराय इदं नमः, शनिश्चराय इदं नमः, वही तुम्हारा अंदर अंदर रिपीट कर दो, शनिश्चराय इदं नमः। ओम शनियारिष्टित संप्राप्ते शनि हवनं चकारयति शनि हवनं प्रवक्ष्यामि प्राणपीडोपशान्तये स्वाहा। शनिश्चराय नमः। शमग्निरग्निभिस्करच्छन्नस्तपति सूर्यः शम्भातो वात्परपापशत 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 स्वाहा। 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 शनिश्चराय नमः। शमग्निरग्निभिस्करच्छन्नस्तपति सूर्यः शम्भातो वात्परपापशत स्वाहा। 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 शनिश्चराय नमः। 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 शमग्निरग्निभिस्करच्छन्नस्तपति सूर्यः शम्भातो वात्परपापशत लास्ट स्वाहा। को आप शमग्निरग्निभिस्करच्छन्नस्तपति सूर्यः शम्भातो वात्परपापशत स्वाहा। शनिश्चराय नमः। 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 शमग्निरग्निभिस्करच्छन्नस्तपति सूर्यः शम्भातो वात्परपापशत स्वाहा। शनिश्चराय ओम नमः। शमग्निरग्निभिस्करच्छन्नस्तपति सूर्यः शम्भातो वात्परपापशत स्वाहा। यमाय सोमगुं सनद यमाय धहुता हविः स्वाहा। प्रजापतेन त्वदेतान्यन्यो विश्वाजातानि प्रजाबभूवात्कामस्तेजुहमस्तन्नोऽस्त्वयत्कुस्यामपदयोरयीणां स्वाहा। देवता प्रत्यत देवता सहित शनेश्वर ग्रह प्रसादसिद्धिरस्तु। शनेश्वर ग्रह दोष परिहारो अस्तु। तथास्तु यजमानस्य जन्मजातकरीत्या स्थानस्थितः शनैश्चरग्रह लग्नात् चतुर्थाष्टमता द्वादशस्थानस्थ शनैश्चरग्रह प्रसादसिद्धिरस्तु। यजमानस्य एलिनाटिषणि 7.5 शनि दोष परिहारोऽस्तु। यजमानस्य सकुटुम्बानां सबन्धुवानां समित्राणां सस्नेहितानाम् आयुष्याभिवृद्धिरस्तु। अनेन राहुग्रह देवता हवनाख्यं करिष्येत्। ओम राह्वाष्टे संप्राप्ते राहु हवनं चकारयेत्। राहु हवनं प्रवक्ष्यामि। यजमानस्य यजमानस्य चक्षुपीडोपशान्तये नमः स्वाहा। राहुग्रहाय नमः। गयानश्चित्र आभुवदूते सदा वृतः सखा आकया श्रेष्ठया वृता स्वाहा। राहुग्रहाय नमः। गयानश्चित्र आभुवदूते सदा वृतः सखा आकया श्रेष्ठया वृता स्वाहा। राहुग्रहाय नमः। गयानश्चित्र आभुवदूते सदा वृतः सखा आकया श्रेष्ठया वृता स्वाहा। राहुग्रहाय नमः। आयङ्गौ पृश्निरक्रमेदसन् मातरं पुनः पितरं च प्रयन्स्व स्वाहा। नमो अस्तु सर्पेभ्यो ये केत पृथिवी मनो ये अंतरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः स्वाहा। यजमानस्य अधिदेवता प्रत्यधिदेवता सहित राहु ग्रह प्रसादिद्वारा यजमानस्य ऋक्षुपीडोपशान्तिरस्तु। तथास्तु। अनेन केतु संप्राप्ते केतु हवनं चकारयेत्। केतु हवनं प्रवक्ष्यामि ज्ञानपीडोपशान्तये स्वाहा। ओं केतुं कृण्वन्न केतवे पेशो मर्या अपेशसे ए समुषद्भ्रजागथा स्वाहा। ओं केतुं कृण्वन्न केतवे पेशो मर्या अपेशसे ए केतवे पेशो मर्या अपेशसे ए समषद्भ्रजागथा स्वाहा। ओं केतुं कृण्वन्न केतवे पेशो मर्या अपेशसे ए समषद्भ्रजागथा स्वाहा। चरित्र चित्रं चितगन्तमस्मे चित्रक्षत्र चित्रतमं वयोधां चन्द्रन्दयं पुरवीरं बृहन्तं चन्द्रचन्द्राभिर्गृणदेकवस्व स्वाहा। ब्रह्मादेवानां पदवे कवीनां शर्विप्राणां महिषां मृगाणां सेनागृहाणागस्पतिर्वनानागुं सोमः पवित्रमत्येत्रेभं स्वाहा। आगमनस्यादिदेवता प्रत्यधिदेवता सहिता केतुगण प्रसाद सिद्धि द्वारा गणमानस्य ज्ञानपीडोपशान्तिरस्तु। तथास्तु। तदङ्ग मृत्युञ्जय हवनाख्यं कर्म करिष्ये। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनमरुवारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनमरुवारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनमरुवारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा। मृत्युञ्जयाय इदं नमः। ओम हौं ओम जुं ओम सः ओम भूर्भुवस्सुवः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् इमं यजमानं यजमानस्य सह कुटुम्बम्। यजमानस्य सह कुटुम्बं भरत्वा यजमानस्य भरद्वाजगोत्रम् आदित्य किशोर्नाम नामधेयस्य सकुटुम्बानां सबन्धूनां समित्राणां आयुष्याभिवृद्ध्यर्थं मृत्योः पालय पालय रोगान् मोचय मोचय आयुर्वर्धय वर्धय अपमृत्युभयं नाशय नाशय दीर्घायुष्मन्तं कुरु कुरु दीर्घ आयुष्मतीं कुरु कुरु आरोग्यवन्तं कुरु कुरु आरोग्यवतीं कुरु कुरु ऐश्वर्यवन्तं कुरु कुरु ऐश्वर्यवतीं कुरु कुरु सहजूं हरौं ॐ उर्वारुकमिव बन्धनान् मृत्योर्मृक्षि यमामृतात् स्वाहा। अमृतमहा मृत्युञ्जयाय इदं नमः भू स्वाहा। अग्नय इदं नमः भुव स्वाहा। वायव इदं नमः सुभ स्वाहा। सूर्यायेदं नमः भूर्भुवस्व स्वाहा। प्रजापतय इदं नमः। यजमानस्य सकल मृत्यु दोष परिहारोस्तु। आयुर्वर्धतां दीर्घमायुः। शनैश्चरग्रह शुभ पूर्णाहद्रव्यदेवताभ्यो नमः। लमित्यादि पञ्चपूजां च करिष्येलं पृथिवीत्वात्मने गन्धं परिकल्पयामि। आकाशत्वात्मने पुष्पं परिकल्पयामि। यं वायुस्तत्त्वात्मने धूपं परिकल्पयामि। तं तिरस्तत्त्वात्मने दीपं परिकल्पयामि। मम अमृततत्त्वात्मने अमृतोपहार नैवेद्यम्। नैवेद्यम् ओम भूर्भुवः स्वः। अतः नैवेद्यम् प्रोक्ष्य परिशिष्कावों भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सत्यं वर्तेन परञ्जगामि। अमृतमस्तु अमृतोपस्थं पूर्णाहुतिर्भगवते नमः। मधुरोपहारान् निवेदयामि। ओम प्राणाय स्वाहा, अपानाय स्वाहा, अव्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा, मध्ये मध्ये पानीयं समर्पयामि। अमृतापिधानवसुतरा पोषणोपयं हस्तौ प्रक्षालय पादौ प्रक्षालय शुद्धारमर्यं समर्पयामि। संसर्वत्वात्मने ताम्बूला सर्वपचारपूजां समर्पयामि नमः। ओम एकं एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्टौ नव दश एकादश द्वादश इत्याज्यं गृहीत्वा प्राणमुखस्तिष्ठन् अनुमदेद। ओम सप्तते अग्ने समिधः सप्तऋक्वा सप्तऋषयः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्मा हिरन्त सप्तयो नीरापृणस्व घृतेन स्वाहा। अग्नये सप्तपदय इदं मम पूर्णाहुतिमुत्तमां जुहोति। सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति। अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति नमः स्वाहा। यजमानस्य पूर्णाहुतिमुहूर्तस्य मुहूर्तोऽस्तु। एतत्सुमुहूर्तकाले सूर्यादीनां ग्रहाणां ग्रहाणामत्यन्त आनुकूल्यता फलसिद्धिरस्तु। भोलियज्ञेश्वर भगवान् की जय। अनेन संकल्पितहवनेन भगवान् सर्वात्मकः सर्वं श्री यज्ञेश्वरार्पणमस्तु। यज्ञेश्वर सुप्रीणातु। स्वस्ति श्रद्धां मेधां प्रज्ञां विद्यां बुद्धिं श्रियं बलं पुष्यं धीरः आरोग्यं देहि मे हव्यवाहन श्रियं देहि मे हव्यवाहन। ओम नमः इति चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु। अहं वो अभिवादये। अहं वो अभिवादये। जी तुम्हारा पूजा कंप्लीट हो गया। ये प्रसाद और ये हवन का विभूति और अक्षता पूरा तुमको कुरियर के साथ आता हूँ। Thank you so much for booking. Thank you Aditya ji. Thank you so much.